දේව කතා. සියලු මිල මුදල් ධන සම්පත්වලට අධිපතිත්වය දරමින් දිවනිතින් බලා අසරණ සත්වයන් හට නිරතුරුවම උපකාර කරන්නා වූ උතුම් කුබේර දෙවියන්ගේ අතිශය රහසිගත බලගතු ස්තෝත්‍ර රත්නයක් දේවකතා YouTube නාලිකාවෙන් අද ඔබ වෙතට ලබා දෙනවා. ඔබ මිල මුදල් අගහිඟකම් නිසා පීඩා විඳින්නේ නම්, ණය පරින් මිරිකී ජීවිතය මහත් දුක්ඛම් කටළු මැද ගත කරන්නේ නම්, කරන කියන රැකී රක්ෂා ආදීන් ප්‍රමාණවත් වැටුපක් නොලබන්නේ නම්, කුබේර දෙවියන් සිහිකොට මෙම උතුම් ස්තෝත්‍ර රත්නය නිතර ශ්‍රවණය කරන්නේ නම් ඔබගේ සියලු දුක් පීඩා දුරු වී ධන සම්පත් වර්ධනය වීමට උතුම් කුබේර දෙවියන්ගේ ආශිර්වාදය ඔබට නිසැකවම ලැබෙනවා. යමෙක් දිනපතා උදෑසන මෙම ස්තෝත්‍ර රත්නය ශ්‍රවණය කරන්නේ නම් ඔහු හට දෙව්ලොව අධිපති ඉන්ද්‍ර දෙවියන් හා සමානව මහා ධනස්කන්ධයක් ලැබෙන බව මේ උතුම් ස්තෝත්‍ර රත්නය තුලම සඳහන් වීමෙන් මෙහි ගැප්ප ඇති අසීමිත විශ්ව ශක්තිය මොන තරම්ද යන්න ඔබටද වටහා ගත හැක. कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यद्यरक्षक राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेशाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन्न सम्प्रीतः अमृतास्वादन प्रिय अलकापुरसंवासी अहङ्कार विवर्जितः उद्दार बुद्धिरुद्दाम वैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रिय शान्तः शुद्धगुणोपेत शाश्वतः शुद्धविग्रह सर्वागमज्ञो सुमति सर्वदेवगणार्चक शङ्खहस्तधर श्रीमान् परं ज्योति परात्पर क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सल परोपकारी पापघ्न तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभव विश्वख्यातो वीतभय अनन्तानन्तसौख्यद प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिकप्रियः
दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यद्यरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेशाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययो चन्न सम्प्रीतः अमृतास्वादनप्रिय अलकापुरसंवासी अहङ्कारविवर्जितः उद्दारबुद्धिरुद्दाम वैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमती सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्पर क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्न तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभव विश्वख्यातो वीतभय अनन्तानन्तसौख्यद प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यद्यरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेशाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययो चन्न सम्प्रीतः अमृतास्वादनप्रिय अलकापुरसंवासी
संवासी अहङ्कारविवर्जितः उद्दारबुद्धिरुद्दाम वैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगशुद्धो शङ्कराराधनप्रिय शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमती सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्पर शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्न तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभव विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यद्यरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेशाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोचन्न सम्प्रीतः अमृतास्वादनप्रिय अलकापुरसंवासी अहङ्कारविवर्जितः उद्दारबुद्धिरुद्दाम वैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगशुद्धो शङ्कराराधनप्रिय शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमती सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्पर शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्न तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभव विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मी
प्रियतमो धनाढ्यो धनिक्प्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोचन्न सम्प्रीतः अमृतास्वादनप्रिय अलकापुरसंवासी अहङ्कारविवर्जितः उद्दारबुद्धिरुत्तामवैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रिय शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमती सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्पर क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्न तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभव विश्वख्यातो वीतभय अनन्तानन्तसौख्यद प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिक्प्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्न दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः
अव्ययोर्चन्नसम्प्रीतः अमृतास्वादनप्रियः अहङ्कारविवर्जितः उद्दारबुद्धिरुत्तामवैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनश्रीधराजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिक्प्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धीरव्रतः दिव्यलक्षणसम्पन्नः दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धि धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकार निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीश महागुणगणान्वितः याज्ञिको यजनासक्तः यद्गभुग्यद्यरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेशाद्यः वियद्गमन्मानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्द सर्वशक्तिसमन्वितः सामदानरतसौम्यर्ह सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवः श्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन्नसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उद्दारबुद्धिरुत्तामवैभवो नरवाहन किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधर श्रीमान् परं ज्योति परात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः तान्तः सर्वगुणोपेतः सुरेन्द्रसंवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्